नमस्ते। संस्कृतव्यवहारसाहस्री शिष्टाचारः। हरिः ओम्। सुप्रभातम्। नमस्ते। नमस्कारः। शुभरात्रिः। धन्यवादः। स्वागतम्। क्षम्यताम्। चिन्ता मास्तु। कृपया पुनः मिलामः। अस्तु। श्रीमन्, आर्ये, महोदये, साधु साधु, समीचीनम्। नमस्ते। नमस्ते। संस्कृतव्यवहारसाहस्री। परिचयः। भवतः नाम किम्? भवत्याः नाम किम्? मम नाम श्रीनाथः। एषः मम मित्रं गणेशः। भवान् किं करोति? अहम् अध्यापकः अस्मि। एषा मम सखी भवानी। भवती किं करोति? अहं विद्यार्थिनी अस्मि। अधिकारी अधिकारिणी, प्राध्यापकः प्राध्यापिका, न्यायवादी न्यायवादिनी, व्याख्याता व्याख्यात्री, अभियन्ता अभियन्त्री, लिपिकारः लिपिकारिणी, विक्रयिकः विक्रयिका। भवान् कुत्र कार्यं करोति? अहं यन्त्रागारे कार्यं करोमि। अहं कार्यालये कार्यं करोमि। अहं वित्तकोशे कार्यं करोमि। अहं माध्यमिकविद्यालये कार्यं करोमि। अहं महाविद्यालये कार्यं करोमि। अहं चिकित्सालये कार्यं करोमि। भवान् कस्यां कक्षायां पठति? अहं स्नातकप्रथमवर्षे पठामि। नमस्ते। नमस्ते। संस्कृतव्यवहारसाहस्री। भवान् किं पठति? अहं विज्ञानं पठामि। भवतः गृहं कुत्र अस्ति? मम गृहमपि जयनगरे अस्ति। जयनगरे कुत्र? न्यायालयभवनस्य पार्श्वे या वीथिः अस्ति तस्याम्। आगच्छतु कदापि मम गृहम्। आम्, अवश्यम् आगमिष्यामि। कथम् अस्ति भवान्? अहं कुशली अस्मि। कुशलं किम्? आम्, कुशलम्। गृहे सर्वे कुशलिनः किम्? आम्, सर्वे कुशलिनः। कः विशेषः? का वार्ता? कोऽपि विशेषः? भवान् एव वदतु। भवान् कुतः आगच्छति? अहं गृहतः आगच्छामि। अहं शालातः आगच्छामि। अहं तः आगच्छामि। भवान् कुत्र गच्छति? नमस्ते। नमस्ते। संस्कृतव्यवहारसाहस्री। अहं कार्यालयं गच्छामि। अहं गृहं गच्छामि। अहं पाठशालां गच्छामि। अहं विपणिं गच्छामि। भवतः विषये श्रुतवान् आसम्। मेलनेन बहु सन्तोषः। भवन्तं कुत्रापि दृष्टवान्। भवान् संस्कृतशिबिरम् आगतवान् किम्? तर्हि कुत्र दृष्टवान्? आम्, तर्हि तत्रैव दृष्टवान्। मित्रमेलनम्। हरिः ओम्। कथम् अस्ति भवान्? अहं सम्यक् अस्मि। एषु दिनेषु भवतः दर्शनमेव नास्ति। एषु दिनेषु बहु कार्यव्यस्तः अस्मि। कुत्र आसीत् भवती एतावन्ति दिनानि? ह्यः एव भवतीं स्मृतवान्। नमस्ते। नमस्ते। संस्कृतव्यवहारसाहस्री। अहं शिमलानगरं गतवती आसम्। वयं सर्वे मिलित्वा एव तत्र गच्छामः। परश्वः किम्? कस्मिन् समये? 3 वादने किम्?
3 मम अन्यत् कार्यम् अस्ति। तर्हि 4 गच्छामः। अस्तु। किमर्थं विलम्बः? प्रस्थानसमये मम यानस्य चक्रं भ्रष्टम् अभवत्। वयं बहुकालं प्रतीक्षितवन्तः। क्षम्यतां, मम कार्यमेव न समाप्तम्। तद्दिने भवान् किमर्थं न आगतवान्? तद्विषये पूर्णतया विस्मृतवान् एव। अन्ये सर्वे आगतवन्तः आसन् किम्? आम्, वृन्दां विहाय अन्ये सर्वे आगतवन्तः। मम अपि बहु इच्छा आसीत्, किन्तु न शक्तवान्। नमस्ते। नमस्ते। संस्कृतव्यवहारसाहस्री। ह्यः भवतीं बहुवारं दूरभाषां कृतवती। वयं सर्वे मम मातुलगृहं गतवन्तः। अद्य अत्र कथम् आगमनम्? अत्र वित्तकोशे किञ्चित् कार्यम् आसीत्। अत्र त्वरितकार्यम् आसीत्, अतः आगतवती। भवान् एव किं? दूरतः न ज्ञातवान् एव। बहु कृशः अभवत् भवान्। मम विषमज्वरः जातः आसीत्। आगच्छतु, गृहं गच्छामः। इदानीं किम्? इदानीं किञ्चित् कष्टम्। किं मित्र एवं वदति? किञ्चित् कालं तिष्ठतु। इदानीं न शक्यते भोः। किमर्थम् एव त्वरा? इतोपि समयः अस्ति खलु? नास्ति मित्र, इतः तत्र प्राप्त्यर्थम् एव 1 घण्टा आवश्यकी। नमस्ते। संस्कृतव्यवहारसाहस्री। यथा भवान् इच्छति। अभिनन्दनं, भवत्या उद्योगः लब्धः इति श्रुतम्। आम्, धन्यवादः। कुत्र उद्योगं करोति भवती? कस्याञ्चित् विज्ञापनसंस्थायां कार्यं करोमि। मिष्टान्नं कदा ददाति? मङ्गलवासरे गृहमेव आगच्छतु। इदानीं मया त्वरणीयम्। तिष्ठतु सखी, काफी पिबामः। अस्तु, पिबामः। क्षम्यतां, स्थातुं मम समयः नास्ति। पुनः कदा मेलिष्यामः? श्वः सायं मेलिष्यामः किम्? आम्, तत्रैव आगमिष्यामि। भवतः नूतनं गृहं कुत्र अस्ति? एषः मम गृहसङ्केतः। ओहो, मम भगिन्याः गृहसमीपे अस्ति। नमस्ते। संस्कृतव्यवहारसाहस्री। मम पत्रं प्राप्तवान् किम्? आम्, इदानीमेव प्राप्तवान्। अत्र कति दिनानि तिष्ठति भवान्? इतोपि दिनद्वयम् अस्मि। तर्हि भवन्तं गृहे एव पश्यामि। भवतः समीपे सम्भाषणीयम् अस्ति। यदा कदापि आगच्छतु। मोहनस्य दुर्घटना अभवत् इति श्रुतवान्। आम्, सः स्टोकात् मुक्तः। तेन सह मिलितवान् किं भवान्? कस्मिन् चिकित्सालये अस्ति सः? सः लोहिया चिकित्सालये अस्ति। एतां वार्तां श्रुतवती किम्? चिन्तां मा करोतु, सर्वं सम्यक् भविष्यति। भवती अपि एतत् अङ्गीकरोति किम्? भवान् अपि कथं विश्वासं कृतवान्? तस्य कथनशौल्या एव अहं प्रभावितः। सुलभतया तस्य जाले पतितवान्। एवं भवति कदाचित्। नमस्ते। संस्कृतव्यवहारसाहस्री। अस्माकं मेलनानन्तरं बहुकालः अतीतः। समयः कथम् अतिशीघ्रम् अतीतः। युक्ते समये आगतवान्। किञ्चित् कालं भवतः यानं ददाति किम्? इदानीं मया अपि अन्यत्र गन्तव्यम् अस्ति। अहं शीघ्रं प्रत्यागमिष्यामि। कदा प्रत्यागमिष्यति? अर्धघण्टाभ्यन्तरे आगच्छामि।
याने तैलं नास्ति। एवं किम्? चिन्ता नास्ति, परिहासाय उक्तवान् मित्र। अन्यथा मा चिन्तयतु। एकनिमेषस्य विलम्बः चेत् अहम् अगमिष्यम्। एषः एकः आगत्य सर्वदा पीडयति। सः गतवान् किम्? भवन्तं द्रष्टुं सः पुनः आगच्छति खलु? सः विश्वासयोग्यः किम्? नमस्ते। संस्कृतव्यवहारसाहस्री। वक्तुं न शक्यते। भवान् आगच्छति किम् अस्माभिः सह? आगच्छतु, किञ्चित् अटित्वा आगच्छामः। शीतपेयं पाययति किं भवान्? शीतपेयं मास्तु, पयोहिमं खादामः। शीघ्रं गच्छामः भोः, नो चेत् माता तर्जयति। कथं गच्छति भवती तत्र? अहं पादाभ्यां गच्छामि। अहमपि किञ्चित् दूरं भवत्या सह आगच्छामि। प्रयाणम्। इतः विकासपुरीं गन्तुं लोकयानं लभ्यते किम्? आम्, लभ्यते। जनकपुरी लोकयानस्य का संख्या? 77,265 च लोकयानद्वयमपि जनकपुरीं गच्छति। तस्मिन् लोकयाने महान् सम्मर्दः अस्ति। तस्मिन् लोकयाने संख्याफलकं वा नामफलकं वा किमपि नास्ति। नमस्ते। संस्कृतं व्यवहारसाहस्री। इदानीम् एव एकं तीव्रगतिलोकयानं गतम्। शीघ्रम् आगच्छतु, लोकयानं प्रस्थितम्। वातायनसमीपे रिक्तं स्थलम् अस्ति। कदा वा निर्गच्छति एतत् लोकयानम्? निर्गमनसमयः 10:06 अस्ति। अग्रे गच्छतु, परिवर्तं ददातु। अग्रिमस्थानके अवतरणीयं किम्? अहं यात्रापत्रं क्रीणामि। गिरिनगरार्थं यात्रापत्रद्वयं ददातु। शीघ्रम् अवतरतु। बहु दूरे अस्ति किम्? इतः केवलं 10 निमेषाणां मार्गः। रेलयानम्। यात्रापत्रं कुत्र क्रेतव्यम्? यात्रापत्रस्य क्रयणस्थानं तत्र अस्ति, पश्यतु। तत्र बहु दीर्घः अनुपङ्क्तिः अस्ति। आरक्षणस्य प्रार्थनापत्रं कुत्र लभ्यते? नमस्ते। संस्कृतव्यवहारसाहस्री। पृच्छाविभागे पृच्छामः। 10दिनाङ्कस्य कृते आरक्षणं न लब्धम् एव भोः। 5 स्थानकप्रवेशकानि ददातु। आरक्षणं निश्चितम् अभवत् किम्? न, इतोपि प्रतीक्षासूच्याम् अस्ति। भवत्याः यानकक्षस्य कः क्रमाङ्कः? भवतः आसनक्रमाङ्कः कः? मम आसनक्रमाङ्कः 29 अस्ति। GT यानस्य घण्टात्रयस्य विलम्बः। भवतां कति यानपेटिकाः सन्ति? बहु अधिकवस्तूनि सन्ति। भारवाहकः आवश्यकः एव। धनविषये जागरूकः भवतु। सर्वं स्वीकृतवान् किल? भवान् शीघ्रं न गच्छति चेत् यानं न लभ्यते। यात्रापत्रस्य किं मूल्यम्? यात्रापत्रनिरीक्षकं निवेदयामः। नमस्ते। संस्कृतव्यवहारसाहस्री। यानम् अत्र कियत् कालं तिष्ठति? निमेषत्रयं केवलम्। यानं देहलीं कस्मिन् समये प्राप्नोति? 10 वादने प्राप्नोति। इतोपि घण्टाद्वयम् अस्ति।
किञ्चित् समञ्जनं कुर्मः। कृपया सर्वबन्धकं स्वीकरोतु। एतत् व्यजनं न चलति। वातायनम् उद्घाटयति किम्? अवश्यम्। प्रवासतः प्रतिनिवर्तनम्। कदा आगतवती? अद्य प्रातः आगतवती। केन यानेन आगतवती? अहं हिमाचल एक्स्प्रेस् यानेन आगतवती। कथम् आसीत् प्रवासः? उत्तमम् आसीत्। कति दिनानां प्रवासः आसीत्? 10 दिनानां। तत्र अहं दिनत्रयं स्थितवती। नमस्ते, संस्कृतव्यवहारसाहस्री। एकाकिनी गतवती किम्? न, अहं मम परिवारेण सह गतवती। बहु श्रान्तः अस्मि भोः। मार्गे दुर्घटना अभवत्। विशेषतया कोऽपि न व्रणितः। लोकयानेन गच्छामः। कः तदर्थं प्रतीक्षते भोः? त्रिचक्रिकया एव गच्छामः। कदा प्रस्थितवान्? परह्यः रात्रौ प्रस्थितवान्। किं सर्वं दृष्टवान्? गङ्गोत्री बहु सुन्दरी अस्ति भोः। सः जलप्रपातः नाम महत् अद्भुतम्। तत् अहं द्रष्टुं न शक्तवती। दीपावलीकारणतः याने महान् सम्मर्दः आसीत्। अविस्मरणीयः प्रवासः आसीत्। छात्राः: कस्मिन् महाविद्यालये पठति भवती? नमस्ते, संस्कृतव्यवहारसाहस्री। अहं विश्वेश्वरय्या अभियान्त्रिकमहाविद्यालये पठामि। अस्माकं भौतिकशास्त्रस्य अध्यापकः उत्तमः अस्ति। प्रथमकालांशं न आगतवान्? अद्य उत्थाने विलम्बः अभवत्। लोकयानं न प्राप्तम्। अर्थशास्त्रस्य व्याख्याता न आगतवान्। अद्य महाविद्यालये परिचर्चा स्पर्धा अस्ति। भवती भागं गृह्णाति किम्? न, मम सखी भागं गृह्णाति। एतत् पुस्तकम् अद्य प्रत्यर्पणीयं भोः, नो चेत् दण्डः दातव्यः भवेत्। अद्य चलच्चित्रं द्रष्टुं गच्छामः किम्? श्वः जीवशास्त्रस्य प्रात्यक्षिकपरीक्षा अस्ति सखे। भवत्याः टिप्पणीं ददाति किम्? ह्यः एव गिरीशः स्वीकृतवान्। अद्य गृहे एव त्यक्त्वा आगतवती। तद्दिने अहं वर्गं न आगतवान् आसम्। नमस्ते, संस्कृतव्यवहारसाहस्री। एकनिमिषार्थं लेखनीं ददातु मित्र। प्रतिदातुं मा विस्मरतु। आगच्छतु भोः, क्रीडामः। जोशीमहोदयस्य कक्ष्या अस्ति किम् अद्य? पदवी 93तमे वर्षे समापिता किम्? सम्यक् न स्मरामि भोः। एतां दीर्घकथां पठितवान् किम्? बहु पूर्वमेव पठितवान्। अद्य कक्ष्याः न भविष्यन्ति। प्राचार्यः बहु कठोरः अस्ति भोः। परीक्षा लेखनीया चेत् 70% उपस्थितिः अनिवार्या एव। वार्षिकोत्सवे वयम् एकं संस्कृतनाटकं कुर्मः। श्वः छात्रासङ्घस्य निर्वाचनं भविष्यति। एतस्मिन् वर्षे पाठनशुल्कं वर्धितम् अस्ति।
परीक्षारम्भः कदा इति ज्ञातं किम्? आम्, वेलापत्रिका ह्यः एव आगता। नमस्ते, संस्कृतव्यवहारसाहस्री। प्रश्नपत्रयोः मध्ये अवकाशः अस्ति किम्? केवलं दिनद्वयस्य अस्ति। परीक्षा अग्रे नीता। सज्जता कथम् अस्ति? पठितं किमपि न स्मरामि भोः। तृतीयपत्रस्य पाठ्यांशः एव न समाप्तः। प्रवेशपत्रं परश्वः लप्स्यते। परीक्षासमयः कः? प्रातः 8:00 तः 10:00। किं परीक्षाकेन्द्रं प्राप्तवती भवती? केन्द्रं मम गृहस्य समीपे अस्ति। प्रश्नपत्रं कथम् आसीत्? अतीव सुलभम् आसीत्। बहु क्लिष्टम् आसीत्। सामान्यम् आसीत्। समयः अपर्याप्तः अभवत्। प्रश्नेषु विकल्पः एव न आसीत्। नमस्ते, संस्कृतव्यवहारसाहस्री। अहं प्रश्नद्वयस्य उत्तरं लेखितुं न शक्तवती। प्रात्यक्षिकपरीक्षा समाप्ता। प्रात्यक्षिकपरीक्षायाः परीक्षकः उत्तमः आसीत्। मौखिकपरीक्षा कथम् अभवत्? सम्यक् न आसीत्। फलितांशः कदा प्रकटितः भविष्यति? इतोपि एकमासः अस्ति। अग्रिमसप्ताहे प्रकटितः भविष्यति। प्रतिशतं कति अङ्काः प्राप्ताः? मम 80% अङ्काः आगताः। सः एकस्मिन् विषये अनुत्तीर्णः। अङ्कद्वयेन मम प्रथमस्थानं गतम्। तस्य फलितांशः निरुद्धः अस्ति। सा एतस्य पत्रस्य पुनर्मूल्याङ्कनार्थम् आवेदनं करिष्यति। इतः परं मासद्वयस्य विरामः। अग्रिमवर्षे अहं सम्यक् अध्ययनं करिष्यामि। नमस्ते।